सम्पूज्यावाहनाद्यैस्तत् उपचारै सदक्षिणम् वस्त्रभूषणगन्धाद्यै पूजिताय यतात्मने आचार्याय सुधीर्दत्त्वा मुक्तः स्याद्भवबन्धने एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात्पुराणं तु श्रीमद्भागवतं शुभम् धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः। कुमारा ऊचुः इति ते कथितं सर्वं किं भूय श्रोतुमिच्छसि श्रीमद्भागवते नैव भुक्तिमुक्तिकरे स्थिते। सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथा विदिततो देवं तुष्टुवो पुरुषोत्तमं तदन्ते ज्ञानवैराग्य भक्तीनां पुष्टता परा तारुण्यं परमं चाभूत् सर्वभूतमनोहरम् नारदश्च कृतार्थो भूत् सिद्धे स्वीये मनोरथे पुलके कृत सर्वाङ्गः परमानन्दसंभृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेम गद्गदया वाचा तानुवाच कृताञ्जलिः। नारद उवाच धन्योऽस्म्यन्युगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते। सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्या परमोरुतेजसम् सद्य समुत्थाय ददुर्महासनम् प्रीत्या सुरर्षिस्तमपूजयत् सुखम् स्थितो वदत् संशृणुतामलाम् गिरम्। श्रीशुक उवाच निगमकल्पतरुर्गलितं फलम् शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः धर्म प्रोज्झितकैत्रवोऽत्र परमो निर्मत्सराणां सदाम् वेद्यम् वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परेरीश्वर सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तस्तणात्। श्रीमद्भागवतं पुराणतिलकम् यद्वैष्णवानां धनम् यस्मिन् पारमहंस्यमेवममलम् ज्ञानम् परम् गीयते यत्र ज्ञानविरागभक्तिसहितम् नैष्कर्म्यमाविष्कृतम् तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययम् रसः अतः पिबन्तु सद्भाग्या मा मुञ्चत कर्हिचित्। सूत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासेत् प्रह्लाद बल्युद्धव फाल्गुनादिभिः वृत्तासुरर्षिस्तमपूजयच्च तान् दृष्ट्वा प्रसन्नं महदासने हरिम् ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्तालधारे तरलगतितया चोद्धव कांस्यधारे वीणाधारे सुरर्षीश्वरकुशलतया रागकर्तार्जुनोऽभूत् इन्द्रो वादिन मृदङ्गम् जय जय सुकरा कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम्
अलौकिकम् कीर्तनमेतदीक्ष्य हरे प्रसन्नोऽपि वचो ब्रवीत्तत मत्तो वरम् भाववृतादृणुध्वम् प्रीता कथा कीर्तनतोऽस्मि साम्प्रतम् श्रुत्वेति तद्वाक्यमते प्रसन्नाः प्रेमार्धचित्रा हरिमुचिरेते नगाः गाथासु च सर्वभक्तै रेभे स्वया भाव्यमिति प्रयत्नात् मनोरथोऽयम् परिपूरणीय तथेति चोक्त्वान्तरधीयताच्युतः ततो न मत्तच्चरणेषु नारद तथा शुकादेन पितापसांश्च अथ प्रहृष्टा परिनष्टमोहाः सर्वे ययोपेतकथामृतास्ते भक्ते सुताभ्याम् सह रक्षिता सा शास्त्रे स्वकीये तदा शुकेन अतो हरिर्भागवतस्य सेवना चित्तम् समायाति हि वैष्णवानाम् दारिद्र्यदुःखज्वरदाहितानाम् मायापिशाचे परिमर्दितानाम् संसारसिन्धौ परिपातितानाम् क्षेमाय वै भागवतम् प्रगर्जते। शौनक उवाच शुकेनोक्तम् कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कदा ब्राह्म्ये छिन्दि मे संशयम् त्विमम्। सूत उवाच आकृष्ण निर्गमा 30 वर्षाधिकगते कलौ नवमेतो नभस्ये च कथारम्भम् शुको करोत् परीक्षिच्छ्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचो नवम्याम् च धेनुजो कथयत् कथाम् तस्मादपि कलौ प्राप्ते 30 वर्षगते सति ओचुरुर्जे सिते पक्षे नवम्याम् ब्रह्मणस्तुताः इत्येतत्ते समाख्यातम् यत् पृष्टोऽहम् त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियम् सकलकल्मषनाशनम् च मुक्त्येकहेतुमिह भक्तिविलासकारे सन्तः कथानकमिदम् पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किम् स्वपुरुषमपि वीक्ष्य पासहस्तम् वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्य नृणाम् न वैष्णवानाम् असारे संसारे विषय विषसङ्गाकुलधिया क्षणार्धम् क्षेमार्धम् पिबत शुकगाथा तुलसुधाम् किमर्थम् व्यर्थम् भो व्रजत कुपते कुत्सित कथे परीक्षित् साक्षे यच्छ्रवणगतमुक्त्युक्ति कथने रसप्रवाह संस्थेन श्रीशुकेनेरिता कथा कण्ठे संबध्यते येन स वैकुण्ठ प्रभुर्भवेत् इति च परमगुह्यम् सर्वसिद्धान्तसिद्धम् सपदि निगदितम् ते शास्त्रपुञ्जम् विलोक्य जगति शुककथातो निर्मलम् नास्ति किञ्चित् पिब परसुखहेतोर्द्वादश स्कन्धसारम् एताम् यो नियततया शृणोति भक्त्या यश्चैनाम् कथयति शुद्ध वैष्णवाग्रे तौ सम्यक् विधिकरणात् फलम् लभेते यथार्थ्यान्न हि भुवे किमप्यसाध्यम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत माहात्म्ये श्रवणविधिकथनम् नाम 6ोऽध्यायः। ॐ तत्सत् श्रीगणेशाय नमः। श्रीमद्भागवत महापुराणम् प्रारभ्यते। प्रथमः स्कन्धः। अथ प्रथमोऽध्यायः। श्री सूत जी से शौनकादि ऋषियों का प्रश्न। जन्माद्यस्य यतो न वयादितरता चार्थेष्वभिज्ञ स्वराट् तेने ब्रह्म हृदाय आदि कवये मुह्यन्ति यत्सूरयः तेजो वारि मृदम् यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यम् परम् धीमहि धर्म प्रोज्झित कैतवोऽत्र परमो निर्मत्सराणाम् सताम् वेद्यम् वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किम् वा परेरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तच्छणात् निगमकल्पतरोर्गलितम् फलम् शुकमुखादमृतद्रवसंयुतम्
पिबत भागवतम् रसमालयम् मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रम् स्वर्गाय लोकाय सहस्रसममासत